विश्वतो वृत्वा तिष्ठत् दशाङ्गुलम् पुरुष एवेदगुं सर्वम् यद्भूतं यच्च भव्यम् उतामृतत्वस्येषा नः नातिरोहति एतावानस्य महिमा जागश्च पुरुषः पादोऽस्य विश्वभूतानि त्रिपादस्यावृतं दिवि त्रिपादोर्ध्वो दैत्पुरुषः स्येहाभवात् पुनः ततो विश्वं व्यक्रामत् साजनानशने अभि तस्माद्विराड जायत विराजो अधिपुरुषः स जातोऽप्यरुच्यत पश्चाद्भूमिमथो पुरः यत्पुरुषेण हविषा यज्ञमदन्वत वसन्तो अस्यासीदाद्यम् ग्रीष्मयिध्म शरद्धविः सप्तास्यासन् परिधयः सप्तसमिधः कृताः देवायद्यज्ञं तन्वानाः बद्धन् पुरुषं पशुं तैयज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमकृतः तेन देवा अयजन्त साध्यार्षयश्च तस्माद्यज्ञात् सर्वहुतः हृतं मृषदाज्यं पशोगस्तागश्च क्रवायुव्यान् अरण्यान् ग्राम्याश्च ये तस्माद्यज्ञात् सर्वहुतः सामानि जज्ञिरे छन्दागुंसि जज्ञिरे तस्मात् रजस्तस्मादजायत तस्मादश्व अजायन्त एके च भजारतः गावः जज्ञिरे तस्मात् जाता अजावजः यत्पुरुषं व्यदधुः पिताव्यकल्पयन् मुखं किमस्य कौ बाहुरूपादावुच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः पूरु तदस्य यद्वैश्यः शूद्र अजायत चन्द्रमा मनसो जातः चक्षुः सूर्य अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्यासीदन्तरिक्षम् शीर्ष्णाद्यौः समवर्त तद्भ्यां भूमिर्दिशश्रोत्रात् लोकागु अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदन यदास्ते धाता पुरस्ताद्यमुदा जहार प्रविद्वान् प्रदिशश्च तस्रः तमेवं विद्वानमृत इह भवति नान्यबन्धा अजनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः आनि धर्माणि प्रथमान्यासन् तेहनाकं महिमानः सचन्ते यत्र पूर्वे साध्यासन्ति देवाः अद्भ्यः सम्भूतः पृथिव्यैरसा च विश्वकर्मणः समवर्तताधि तस्य त्वष्टा विदधत् द्रूपमेति पुरुषस्य विश्व माजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्ताद् तमेवं विद्वानमृत इह भवति अन्यः
पन्था विद्यते जनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिम् परिजेनां वदमिच्छन्ति वेधसः यो देवेभ्य आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मये ऋचं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वशे हरिश्च ते लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्याक्तम् इष्टं मनिषाणा अमं मनिषाणा सर्वं मनिषाणा सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवं विश्वं नारायणं देवमक्षरं परमं प्रभुं विश्वतः परमं नित्यं विश्वं नारायणगुहरिं विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवते मतिं विश्वस्यात्मेश्वरगुंशाश्वतगुं शिवमच्युतम् नारायणं महाज्ञेयं विश्वात्मानं परायणम् नारायण परं ब्रह्म तत्त्वं नारायणः परः नारायण परो ज्योतिरात्मा नारायणः परः यच्च किञ्चिज्जगद्यस्मिन् दृश्यते श्रूयते पिबा अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणस्थितः अनन्तमव्ययं कविगुंसमुद्रेन्दं विश्वशम्भुवं पद्मकोशप्रतीकाशकं हृदयं चाप्यधोमुखम् अथोरिक्त्या विरस्यान्तु नाभ्यामुपरि तिष्ठति हृदयं तद्विजानीयाद्विश्वस्यायतनं महत् सन्दरगुं शिलाभिस्तुलम्बत्यागोषसन्निभम् तस्यान्ते सुशिरगुं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितम् तस्य मध्ये महानग्निर्विश्वार्चिर्विश्वतो मुखः सोऽग्रभुग्विभजं तिष्ठन्नाहारमजरः कविः
मन्दराय सर्वस्त्वमोदिरात्रमुत्तममर्भवति सर्वस्यापि सर्वस्य दित्यै सर्वमेव तेनाप्नोति सर्वं जयति हरिः ओम्।